ओम श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्रीमात्रे नमः। दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मः ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्नितत्वं, ऋग्वेदस्वरूपं, श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिगान्, शूलं भुशुण्डीं शिरः, शङ्खं सन्ददतीं करैत्रिनयनां, सर्वाङ्गभूषावृतां, नीलाश्मद्युतिमास्यपाददशकां, सेवे महाकालिकां, यामस्तौ स्वपितौ हरौ कमलजो, हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णी सूर्यतनयो यो मनु कथ्यते अष्टमः, निशामय तदुत्पत्तिं विस्तरात् गदतो ममः। महामायानुभावेन यदा मन्वन्तराधिपः, स बभूव महाभागा सावर्णी तनयो रवेः। स्वारोषिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः, सुरदो नाम राजाभूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक् प्रजापुत्रा निरौरसान्, बभूः शत्रवो भूपाकोला विध्वंसिनस्तदा। तस्य तैर्भवद्युद्धम् अति प्रबलदण्डिनः, न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः। ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तसमभागो तैस्तदा प्रबलार्भिः, अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः। कोशो बलं चापहृतं तत्रापि स्वपुरे ततः। ततो मृगयावाज्येन हृतः साम्या स भूपतिः, एकाकी हयमारुह्य जगाम गहनं वनं। स तत् आश्रममद्राक्षि द्विजवरस्य मेधसः, प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं। तधौ कञ्चित् सकालं च मुनिना तेन सत्कृतः, इतः चेत स विरचन् तस्मिन् मुनिवराश्रमेः। सोचिन्तयत्तदा तत्र ममत्वकृष्टचेतनः, मत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत्। मद्वृत्त्यैस्तरैतद्वृत्त्यै धर्मतः पाल्यते न वाः। न जाने स प्रधानो मे शूरहस्ति सदा मदः, मम वैरिवशं यातः कान् भोगानुपलप्यसे। ये ममानुगता नित्यं प्रसादधनभोजनैः, अनुवृत्तिं ध्रुवं तेद्या कुर्वन्त्यन्यमहीभृताम्। असम्यग्व्ययशीलस्तैर्कुर्वद्भिः सततं व्ययं, सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति। एतच्चान्यच सततं चिन्तयामास पार्थिवः, तत्र विप्राश्रमाभाष्ये वैश्यमेकं ददर्श सः। स पृष्ठ तेन कस्त्वं भो एतु आगमनेत्रकः, स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसेः। इत्याकर्णवचस्तस्य भूपते प्रणयोदितं, प्रत्युवाच सतं वैश्य
प्रयाश्रवणतो नृपं। वैश्य उवाच समाधि नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारै निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्धारै पुत्ररादाय मे धनं वनमभ्यागतो दुःखी निरस्तचाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्त्यञ्च स्वजननां च धाराणां चात्र संस्थिताः। किं नु तेषां गृहे क्षेमम् अक्षेमं किन्नु साम्प्रतं कथन्ते किं नु सद्वृत्तां दुर्वृत्ता किं नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसं। वैश्य उवाच एवमेतत् यदा प्राह भवान् अस्मत्कथं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैस्वन्यजा पितृस्नेहं धनलुब्धै निराकृतः पतिस्वजनहार्दञ्च हरितेष्वेव मे मनः। किमेतन्नाभिजानामि जानानपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो धौर्मनस्यञ्च जायते करोमि किं यन्न मनः त्वेषप्रीतिषु निष्ठुरम्। मार्कण्डेय उवाच ततस्तौ सहितौ विप्रा तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ सचिवः पार्थिवः सत्तमः कृत्वा तु तौ यदा न्यायं यदार्हं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवन् त्वामहं प्रष्टुमिच्छामेकं वदस्त्वत् दुःखाय यन्मे मनसा स्वचित्ता यततां विना मम त्वं गतराजस्य राज्याङ्गे शवकिलेशपि जानतोऽपि यदागस्य किमेतं मुनिसत्तमः अयं च निकृतः पुत्रै धारै भृत्यै तदोगितः स्वजनैनश्च संत्यक्ता तेषु हर्दीत्यदापति एवमेष तदाहं च द्यावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहज्ञानिनोरपिः ममास्य च भवत्येषा विवेकान्दस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्दः प्राणिना केचित् रात्रावन्दा तदा परे केचित् दिवा तदा रात्रौ प्राणिनः स्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु ते नहि केवलं यतो हि ज्ञानिना सर्वे पशुपक्षिमृगादयः ज्ञानाञ्च तन्मनुष्याणां एतेषां मृगपक्षिणां मनुष्याण्यञ्च एतेषां तुल्यमन्यत् तदोभयोः ज्ञानेऽपि सति पश्यात्तान् पतङ्गावच चञ्चुषु क्षणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधाः मानुष मनुज व्याघ्र साभिलाषसुतान् प्रतिः लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तदापि ममता वर्ते मोहगर्ते निपातिताः।
महामाया प्रभावेन संसारस्थितिकारिणाः तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः। महामाया हरेश्चैषा तया सम्मोहते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगते तच्चराचरं सैषा प्रसन्नवरदा नृणां भवति मुक्तये सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा साश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवाः तत्सर्वं श्रोतुमिच्छामि तत्त्वो ब्रह्मविदां वरः। ऋषिरुवाच नित्यैवा सा जगन्मूर्ति तया सर्वमिदं ततं तदापि तत्समुत्पत्ति बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदाह उत्पन्नेति तदा लोके सा नित्यापि धीयते योगनिद्रां यदा विष्णु जगत्येकार्णवीकृते आस्तीर्यशेषमभजत् कत्पान्ते भगवान् प्रभुः तदा वासुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्मणमुद्यतौ स नाभिकमले विष्णो स्थितो ब्रह्म प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रस्तुप्य जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरे हरिनेत्रा कृतालयम्। विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वदा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुश्चार्य विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्सन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तदा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतित्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तदा तुष्टि त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तदा शङ्किनी चापिनी भाना भुषुण्डी परिगायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्ततिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाकिलात्मिके
तत्सर्वस्य या शक्ति सा त्वं किं स्तूयसे तदा यया त्वया जगत् स्रष्टा जगत्व्यात्युत्तयो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमीश्वरः विष्णु शरीरग्रहणम् अहमीशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सात्वमितं प्रभावैश्वैरुदारै देवी संस्तुता मोहयैतौ दुरादर्शौ वसुरौ मधुकैटभौ प्रदोभञ्च जगत्स्वामी नीयता अच्युतो लघुः बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसाः विष्णौ प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेऽभ्याथदो रसः निर्गम्य दर्शने तस्ता ब्रह्मणो अव्यक्तजन्मनः उतस्थौ च जगन्नाथ तया मुक्तो जनार्दनः एकार्णवे हि शयना तत्त सदृशे च तौ मधुकैटभौ दुरात्मानामतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्राह्मणं जनितोद्यमौ समुत्थाय ततास्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावत्प्यतिबलोन्मत्तो महामाया विमोहितौ उक्तवन्तो वरोस्मतो वियतामिति केशवम्। श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यावुभावपि किमन्येन वरेणात्र एतावुद्दिवृतं मम। ऋषिर्उवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यात्याभ्यां गदितो भगवान् कमलेक्षणः आवां जहिना यत्रोर्वी सलिलेन परिप्लुताः। ऋषिर्उवाच तदुक्त्वा भगवता शङ्खचक्रगदावृतः कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुतः स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतां सांगायै सायुधायै सपरिवारायै सर्वात्मिकायै वाग्भवबीजादि अधिष्ठात्रै श्रीमहाकाल्यै नमो नमः।